नमस्ते, मम नाम भरतः। अहमद्य पंचतंत्रस्य मित्रभेदतंत्रे विद्यमानां बककर्कटककथां कथयामि। कथायाः परिचय श्लोकः एवमस्ति। भक्षयित्वा बहून् मत्स्यान् उत्तमाधममध्यमान् अतिलौल्याद् बकः कश्चिन् मृतः कर्कटकग्रहात्। अस्ति कस्मिंश्चित् वनप्रदेशे महत्सरः। तत्र कृतालयः एकः बकः वृद्धाभावात् मत्स्यान् व्यापादयितुम् असमर्थः अभवत्। ततश्च क्षुत्क्षामकण्ठः सरस्तीरे अश्रुप्रवाहैः धरातलमभिषिञ्चन् रुरोद। तं दृष्ट्वा कश्चित् कर्कटकः तस्य दुःखेन दुःखितः इदमुवाच, माम, किमद्य त्वया निराहारवृत्तिरनुष्ठीयते? स आह, वत्स, मत्स्यभक्षणे परमवैराग्यम् आगतमस्ति। तेनाहं समीपगतानपि मत्स्यान्न भक्षयामि। कर्कटकः प्राह, माम, किं तद्वैराग्यकारणम्? स आह, वत्स, द्वादशवर्षपर्यन्तम् अस्मिन् सरसि अनावृष्टिः भविष्यति इति दैवज्ञमुखात् मया श्रुतम्। तदेतत् सरः स्वल्पतोयं वर्तते, शीघ्रं शोषं यास्यति, तोयाभावात् सर्वे नाशं यास्यन्ति। तत्तेषां वियोगं द्रष्टुमहम् असमर्थः, अतः प्रायोपवेशनं कृतम्। साम्प्रतं सर्वेषां स्वल्पजलाशयानां जलचराः गुरुजलाशयेषु स्वस्वजनैः नीयन्ते। कर्कटकः तदा कर्ण्य अन्येषामपि तस्य वचनं निवेदयामास। अथ ते सर्वे भयत्रस्तमनसः बकमभ्युपेत्य प्रपच्युः, माम, अस्ति कश्चिदुपायः येन अस्माकं रक्षा भवति? बक आह, नातिदूरे प्रभूतजलस्थानं सरः अस्ति, यच्च अनावृष्ट्या न शोषमेष्यति। यदि कश्चित् मम पृष्ठमारोहति अहं तं तत्र नयामि। अथ ते विश्वासमापन्नाः ताता, मातुला, भ्रातः इति ब्रुवाणाः अहं पूर्वम् इति समन्तात् परितस्तुः। सोऽपि दुष्टाशयः क्रमेण तान् पृष्ठे आरोप्य जलाशयस्य नातिदूरे शिलां समासाद्य तस्यामाक्षिप्य स्वेच्छया भक्षयित्वा भूयोऽपि जलाशयं समासाद्य मिथ्यावार्तासन्देशकैः जलचराणां मनांसि रञ्जयन् नित्यमेव आहारवृत्तिम् अकरोत्। एकस्मिन् दिने कर्कटकं पृष्ठे समारोप्य प्रस्थितः। कर्कटकः दूरादेव अस्थिपर्वतम् अवलोक्य मत्स्यास्थीनि इति परिज्ञाय तमपृच्छत्, माम, कियद्दूरे स जलाशयः? स मन्दधीः जलचरोऽयमिति मत्वा सस्मितमिदमाह, कर्कटक, कुतोऽन्यो जलाशयः? मम प्राणयात्रा इयं, स्मर्यताम् अभीष्टदेवता, त्वामपि अस्यां शिलायां निक्षिप्य भक्षयिष्यामि। तदा कर्कटकः स्ववदनदंशद्वयेन बकस्य मृदुग्रीवां गृहीत्वा मारितवान्। तां बकग्रीवां समादाय शनैः शनैः तज्जलाशयम् आससाद। भोः कर्कटक, किं निवृत्तस्त्वम् इति जलचरैः अभीते कर्कटकः विहस्य उवाच, मूर्खाः, सर्वे जलचराः तेन मिथ्यावादिना वञ्चयित्वा भक्षिताः तदलं सम्भ्रमेण। अधुना सर्वजलचराणां क्षेमं भविष्यति। धन्यवादः।